नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु समर्पयामि दिव्यान्तरिक्षे पयोधाः पयस्वतीः प्रतिशः सन्तु मह्यम् विष्णोरस्य पाजिनः सुरविनो मुखाकर्षण आयुः समर्पयामि पुनर्स्नानं शरं समर्पयामि कृते श्रीभौकृतं वस्य धाम अनुपदमावहमादय स्वाहा कृतं मृगववक्षिहव्यम् स्नानान्ते शुद्धोदकस्नानं समर्पयामि जलं समर्पयामि स्नानं समर्पयामि जलं समर्पयामि समुद्रचर्गो सूर्ये सन्तको समाहितं मेघते ज्योतिरिन्द्राय त्वाजुष्टतमम् पुनरोदकस्नानं जलं समर्पयामि सरस्वतीमपि यन्ति सस्रोतसः सरस्वती रूपञ्चधातु शुद्धोदकस्नानं जलं समर्पयामि परिदधातु विश्वशारिणे यजमानस्य परिधीरसर्गीतः गन्धोदकस्नानान्ते शुद्धोदकस्नानं समर्पयामि जलं समर्पयामि सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव बन्धनानि प्रियोर्क्षीयमामृतात्